नमो नमः। षष्ठकक्ष्यायाः रुचिरा इति पाठपुस्तकस्य अनुशिक्षणे स्वागतम्। एकादशः पाठः। पाठस्य नाम अस्ति पुष्पोत्सवः। अधुना अभ्यासं कुर्मः। प्रथमः अभ्यासः। वचनानुसारं रिक्तस्थानानि पूरयत। प्रथमम् उदाहरणं पश्यन्तु। मन्दिर इति शब्दस्य सप्तमी एकवचने मन्दिरे, द्विवचने मन्दिरयोः, बहुवचने मन्दिरेषु इति रूपाणि भवन्ति। आगच्छन्तु उदाहरणानुसारम् अभ्यासं कुर्मः। उदाहरणे अवसरे इति सप्तमी एकवचने अस्ति। अस्य द्विवचनं किम् अस्ति? अस्य द्विवचनम् अवसरयोः अस्ति। बहुवचनं किं भवति? बहुवचने अवसरेषु भवति। स्थल शब्दस्य सप्तमी विभक्ति द्विवचने स्थलयोः भवति। अस्य एकवचने स्थले, बहुवचने स्थलेषु इति भवति। पुनः उच्चारणं कुर्मः। स्थले, स्थलयोः, स्थलेषु। दिवस इति शब्दस्य सप्तमी विभक्तिं पश्यन्तु। सप्तमी एकवचने दिवसे, द्विवचने दिवसयोः, बहुवचनरूपम् अस्ति दिवसेषु इति। मेलयित्वा पुनः पठामः। दिवसे, दिवसयोः, दिवसेषु इति। क्षेत्र इति शब्दस्य सप्तमी एकवचने क्षेत्रे इति रूपम् अस्ति। इदानीं वदन्तु, द्विवचने बहुवचने च किं किं रूपं भवति? द्विवचने क्षेत्रयोः, बहुवचने क्षेत्रेषु इति भवति। अधुना अस्य सप्तमी विभक्तेः सर्वाणि रूपाणि पठामः। क्षेत्रे, क्षेत्रयोः, क्षेत्रेषु। व्यजन शब्दस्य सप्तमी एकवचने किं रूपं भवति? व्यजन शब्दस्य सप्तमी एकवचने व्यजने इति रूपं भवति। द्विवचने, द्विवचने व्यजनयोः इति अत्र एव अस्ति किल? अस्य बहुवचने रूपं किम् अस्ति? व्यजनेषु इति अस्ति। अधुना सप्तमी विभक्तेः सम्पूर्णानि रूपाणि पठामः। व्यजने, व्यजनयोः, व्यजनेषु इति। पुष्प शब्दस्य सप्तमी एकवचने किं रूपं भवति? एकवचने पुष्पे, द्विवचने, द्विवचने पुष्पयोः इति रूपं भवति। बहुवचनरूपं तु अत्रैव अस्ति। मेलयित्वा पठामः। पुष्पे, पुष्पयोः, पुष्पेषु। एतानि सप्तमी विभक्तिरूपाणि सन्ति। द्वितीयः अभ्यासः। कोष्ठकेषु प्रदत्तशब्देषु उपयुक्तविभक्तिं योजयित्वा रिक्तस्थानानि पूरयत। अत्र सप्तमी विभक्तिशब्दानां योजनेन कथं वाक्यस्य निर्माणं भवति इति अभ्यासः अस्ति। अत्र सप्तमी विभक्तिशब्दान् योजयामः, वाक्यानि च रचयामः। क भागं पश्यन्तु। बहवः उत्सवाः भवन्ति। कोष्ठके किं किम् अस्ति? भारतं, भारते इति पदद्वयम् अस्ति। तयोः सप्तमी विभक्तिरूपं किम्? भारते इति सप्तमी विभक्तिरूपम् अस्ति। अतः उत्तरम् अभवत् भारते बहवः उत्सवाः भवन्ति इति। ख भागं पश्यन्तु। मीनाः वसन्ति। अत्र कोष्ठके सरोवरे, सरोवरात् इति रूपद्वयम् अस्ति। सरोवर शब्दस्य सप्तमी विभक्तिरूपं सरोवरे इति। अतः उत्तरम् अस्ति मीनाः सरोवरे वसन्ति। ग भागं पश्यन्तु। जनाः पुष्पाणि अर्पयन्ति। कोष्ठके किम् अस्ति? कोष्ठके मन्दिरेण, मन्दिरे इति पदद्वयम् अस्ति। तयोः सप्तमी विभक्तिरूपं किम्? सप्तमी विभक्तिरूपं
मन्दिरे इति अस्ति। जनाः पुष्पाणि कुत्र अर्पयन्ति? जनाः मन्दिरे पुष्पाणि अर्पयन्ति। घ भागं पश्यन्तु। खगाः निवसन्ति। कोष्ठके सप्तमी विभक्ति पदम् अस्ति। नीडानि नीडेषु मध्ये नीडेषु एव सप्तमी विभक्ति पदम् अस्ति। खगाः कुत्र निवसन्ति? खगाः नीडेषु निवसन्ति। ङ भागं पश्यन्तु। छात्राः प्रयोगं कुर्वन्ति। कोष्ठके किं किं पदद्वयम् अस्ति? कोष्ठके प्रयोगशालायां तथा प्रयोगशालायाः इति पदद्वयम् अस्ति। सप्तमी विभक्ति पदं किम् अस्ति? प्रयोगशाला शब्दस्य सप्तमी विभक्तौ एकवचने प्रयोगशालायाम् इति रूपं भवति। अतः शुद्धं वाक्यं भवति छात्राः प्रयोगशालायां प्रयोगं कुर्वन्ति। च भागं पश्यन्तु। पुष्पाणि विकसन्ति। कोष्ठकं दृष्ट्वा वदन्तु सप्तमी विभक्तिपदं किम् अस्ति? उद्यानस्य तथा उद्याने इत्यनयोः मध्ये उद्याने इति सप्तमी विभक्तिपदम् अस्ति। पुष्पाणि कुत्र विकसन्ति? उद्याने पुष्पाणि विकसन्ति। तृतीयः अभ्यासः। अधोलिखितानि पदानि आधृत्य सार्थकानि वाक्यानि रचयत। कोष्ठकं पश्यन्तु। तत्र कानि कानि पदानि सन्ति? तत्र प्रथमस्तम्भे वानराः इत्यादि कर्तृपदानि सन्ति। द्वितीये वनेषु इत्यादीनि सप्तमी विभक्तिपदानि सन्ति। तृतीये स्तम्भे तरन्ति नृत्यन्ति इत्यादि क्रियापदानि सन्ति। तेषां मेलनेन सार्थकानि वाक्यानि कानि भवन्ति इति पठामः। तत्र प्रथमं पदं किम् अस्ति? वानराः इति अस्ति। एतत् वानर इति शब्दस्य बहुवचनरूपम् अस्ति। वानराः किं किं कुर्वन्ति? वानराः तरन्ति? न, वानराः न तरन्ति। वानराः किं नृत्यन्ति? न, तर्हि किं कुर्वन्ति? वानराः कूर्दन्ति। सत्यं, वानराः कूर्दन्ति। अधुना वदन्तु वानराः कुत्र कुत्र कूर्दन्ति? वनेषु कूर्दन्ति? आम्, वनेषु कूर्दन्ति। अन्यत्र कुत्र कुत्र कूर्दन्ति? वानराः वृक्षेषु कूर्दन्ति। वानराः उद्याने कूर्दन्ति। अतः वानरपदम् आधृत्य एतानि वाक्यानि भवन्ति। वानराः वनेषु कूर्दन्ति। वानराः वृक्षेषु कूर्दन्ति। वानराः उद्याने कूर्दन्ति। द्वितीयं पदं पश्यन्तु किम् अस्ति? सिंहाः इति अस्ति। सिंहाः किं किं कुर्वन्ति? तरन्ति? न, ते न तरन्ति। तर्हि किं कुर्वन्ति? सिंहाः गर्जन्ति। सत्यं, सिंहाः गर्जन्ति। अधुना कुत्र कुत्र गर्जन्ति इति पश्यामः। सिंहाः वनेषु गर्जन्ति। ते उद्याने गर्जन्ति। ओह, ते उद्याने भवन्ति वा? न, ते उद्याने न भवन्ति। अन्यत्र वृक्षेषु जले आकाशे तु न भवन्ति एव। अतः एकम् एव वाक्यं सार्थकम् अभवत्। सिंहाः वनेषु गर्जन्ति। अन्यत् पदं पठन्तु किम् अस्ति? मयूराः इति अस्ति। मयूराः किं कुर्वन्ति? मयूराः नृत्यन्ति। अधुना वदन्तु मयूराः कुत्र कुत्र नृत्यन्ति? मयूराः वनेषु नृत्यन्ति। मयूराः वृक्षेषु नृत्यन्ति। मयूराः उद्याने नृत्यन्ति। अधुना मत्स्याः इति पदम् आधृत्य सार्थकवाक्यनिर्माणं कुर्मः। मत्स्याः किं कुर्वन्ति? मत्स्याः तरन्ति। मत्स्याः कुत्र तरन्ति? मत्स्याः जले तरन्ति। मत्स्याः वनेषु वृक्षेषु आकाशे
उद्याने च न भवन्ति। अतः एकम् एव वाक्यं भवति मत्स्याः जले तरन्ति। खगाः इति पदं पश्यन्तु। खगाः किं कुर्वन्ति? उत्पतन्ति। खगाः कुत्र उत्पतन्ति? खगाः आकाशे उत्पतन्ति। अन्यत्र कुत्र उत्पतन्ति? वनेषु, वृक्षेषु, आकाशे, उद्याने तु उत्पतनकार्यं न भवति। अतः एकम् एव वाक्यं भवति खगाः आकाशे उत्पतन्ति। प्रिय छात्राः, भवन्तः एतानि वाक्यानि श्रद्धया अभ्यासपुस्तके लिखन्तु। यदि प्रत्येकशब्दं स्वीकृत्य एकम् एव वाक्यनिर्माणं कुर्मः तदा एवं भवन्ति। वानराः वृक्षेषु कूर्दन्ति, सिंहाः वनेषु गर्जन्ति, मयूराः उद्याने नृत्यन्ति, मत्स्याः जले तरन्ति, खगाः आकाशे उत्पतन्ति। अभ्यासः चतुर्थः। प्रश्नानाम् उत्तराणि लिखता। प्रश्नं पश्यन्तु। जनाः पुष्पव्यजनानि कुत्र अर्पयन्ति? पाठं पश्यन्तु। पाठे एषः अंशः अस्ति। जनाः एतानि पुष्पव्यजनानि योगमायामन्दिरे बख्तियार काकी इत्यस्य समाधिस्थले च अर्पयन्ति। अतः उत्तरम् अस्ति जनाः पुष्पव्यजनानि योगमायामन्दिरे बख्तियार काकी इत्यस्य समाधिस्थले च अर्पयन्ति। ख। प्रश्नं पश्यन्तु। पुष्पोत्सवस्य आयोजनं कदा भवति? पाठं पश्यन्तु। पाठे एषः अंशः अस्ति। देहल्याः मेहरौली क्षेत्रे अक्टोबर् मासे अस्य आयोजनं भवति। अधुना स्वयं वक्तुं शक्नुवन्ति वा उत्तरम्? उत्तरं भवति पुष्पोत्सवस्य आयोजनं अक्टोबर् मासे भवति। ग। प्रश्नं पश्यन्तु। अस्माकं भारतदेशः कीदृशः अस्ति? पाठं पश्यन्तु। पाठस्य आदौ एषः अंशः अस्ति। उत्सवप्रियः भारतदेशः। उत्तरं कथं लिखामः? अस्माकं भारतदेशः उत्सवप्रियः अस्ति। घ। भागे पुष्पोत्सवः केन नाम्ना प्रसिद्धः अस्ति इति प्रश्नः अस्ति। अस्य उत्तरज्ञानाय पाठस्य प्रथमभागं पश्यन्तु। तत्र अयं फूल वालों की सैर इति नाम्ना प्रसिद्धः अस्ति इति पाठः अस्ति। अतः उत्तरं पुष्पोत्सवः फूल वालों की सैर इति नाम्ना प्रसिद्धः अस्ति। ङ। भागे प्रश्नः अस्ति। मेहरौली क्षेत्रे कस्याः मन्दिरं कस्य समाधिस्थलं च अस्ति? अस्य उत्तरज्ञानाय पाठं पश्यन्तु। तत्र जनाः एतानि पुष्पव्यजनानि योगमायामन्दिरे बख्तियार काकी इत्यस्य समाधिस्थले च अर्पयन्ति इति पाठे अस्ति। अतः उत्तरं मेहरौली क्षेत्रे योगमायायाः मन्दिरं तथा बख्तियार काकी इत्यस्य समाधिस्थलं च अस्ति। अधुना पंचमम् अभ्यासं पठामः। तत्र कोष्ठकेषु दत्तेषु शब्देषु उचितां विभक्तिं प्रयुज्य वाक्यानि पूरयत इति लिखितः अस्ति। कोष्ठके शब्दस्य मूलरूपं प्रदत्तम् अस्ति। वाक्यानुसारं विभक्तिः योजनीया अस्ति। तदनुसारं शब्देषु विभक्तिं योजयामः। आदौ उदाहरणं पठामः। यथा सरोवरे मीनाः सन्ति। अत्र कोष्ठके सरोवर इति अस्ति। तस्य एव सप्तमी विभक्तौ सरोवरे इति रूपं भवति। अधुना अभ्यासं पश्यन्तु। क। प्रश्नः अस्ति। कच्छपाः भ्रमन्ति इति। कोष्ठके तडाग अस्ति। तडाग शब्दस्य सप्तमी विभक्तौ किं रूपं भवति? तडागे इति भवति। तडागे अर्थात तालाब में इति हिंदी भाषायाम्। अधुना वदन्तु कुत्र कच्छपाः भ्रमन्ति? तडागे कच्छपाः भ्रमन्ति। अतः तडागे इति उत्तरम् अस्ति।
ख भागस्य प्रश्नं पश्यन्तु। सैनिकाः सन्ति। अस्य कोष्ठके शिबिर इति शब्दः अस्ति। वदन्तु सैनिकाः कुत्र सन्ति? सैनिकाः शिबिरे सन्ति। शिबिर शब्दस्य अर्थं जानन्ति वा? आङ्ग्लभाषायाम् अस्य अर्थः कैम्प इति भवति। शिबिर शब्दस्य सप्तमी विभक्तिरूपं शिबिरे भवति। अतः शिबिरे इति आगतम्। ग भागस्य प्रश्नं पश्यन्तु। यानानि धावन्ति। कोष्ठके राजमार्ग इति शब्दः अस्ति। अस्य सप्तमी विभक्तिरूपं किम्? अस्य सप्तमी विभक्तिरूपं राजमार्गे इति। यानानि कुत्र धावन्ति? अस्य उत्तरम् अस्ति यानानि राजमार्गे धावन्ति। राजमार्ग इति शब्दस्य अर्थः अस्ति मुख्यमार्गः। घ भागस्य प्रश्नं पश्यन्तु। रत्नानि सन्ति। कोष्ठके किम् अस्ति? धरा इति अस्ति। धरा इति शब्दस्य सप्तमी विभक्तिरूपं किम्? धरायाम् अस्ति। अतः उत्तरं किं भवति? उत्तरं भवति धरायां रत्नानि सन्ति। धरा इत्युक्ते किम्? धरा इत्युक्ते पृथ्वी इति। धरा शब्दस्य सप्तमी विभक्ति एकवचने धरायाम् इति रूपं भवति। घ भागस्य प्रश्नं पश्यन्तु। बालाः क्रीडन्ति। कोष्ठके किं पदम् अस्ति? कोष्ठके क्रीडाक्षेत्र इति पदम् अस्ति। अस्य सप्तमी विभक्तिपदं किम्? क्रीडाक्षेत्रे इति सप्तमी विभक्तिपदम् अस्ति। अधुना सम्पूर्णं वाक्यं वदन्तु। बालाः क्रीडाक्षेत्रे क्रीडन्ति। षष्ठः अभ्यासः। मञ्जूषातः पदानि चित्वा रिक्तस्थानानि पूरयत। मञ्जूषायां पुष्पेषु गङ्गायां विद्यालये वृक्षयोः उद्यानेषु इति पदानि सन्ति। वाक्यस्य आवश्यकतानुसारम् एतेषां चयनं कृत्वा लिखामः। यथा क भागे अस्ति वयं पठामः। वयं कुत्र पठामः? वयं पुष्पेषु पठामः वा? न। गङ्गायां? न। वयं विद्यालये पठामः। अतः उचितं पदं किम् अस्ति? विद्यालये। विद्यालय इति शब्दस्य सप्तमी विभक्तिरूपं विद्यालये इति भवति। ख भागं पश्यन्तु। जनाः भ्रमन्ति इति वाक्यम् अस्ति। श्रद्धया दृष्ट्वा वदन्तु। जनाः कुत्र भ्रमन्ति? जनाः उद्यानेषु भ्रमन्ति। उद्यान शब्दस्य सप्तमी विभक्ति बहुवचने उद्यानेषु इति रूपं भवति। भ्रमन्ति अर्थात् विहारं कुर्वन्ति इत्यर्थः। ग भागे अस्ति नौकाः सन्ति इति। अत्र उचितं पदं किं भवेत्? नौकाः तु जले एव भवन्ति किल। अतः गङ्गायाम् इति पदम् उचितम् अस्ति। तस्मात् उत्तरं भवति गङ्गायां नौकाः सन्ति। गङ्गा शब्दस्य सप्तमी विभक्ति एकवचने गङ्गायाम् इति रूपं भवति। घ भागं पश्यन्तु। तत्र अस्ति भ्रमराः गुञ्जन्ति। कुत्र भ्रमराः गुञ्जन्ति? भ्रमराः पुष्पेषु गुञ्जन्ति। गुञ्जन्ति इत्युक्ते ध्वनिं कुर्वन्ति इति। यथा सिंहाः गर्जन्ति, चटकाः कूजन्ति, तथैव भ्रमराः गुञ्जन्ति। ङ भागं पश्यन्तु। फलानि पक्वानि सन्ति। किं भवन्तः जानन्ति फलानि कुत्र फलन्ति? फलानि वृक्षेषु फलन्ति। मञ्जूषायां पश्यन्तु। किं पदम् अस्ति? मञ्जूषायां वृक्षयोः अस्ति। एतत् सप्तमी विभक्ति द्विवचनस्य रूपम् अस्ति। एतत् अपि उचितम् अस्ति। अतः उत्तरम् अस्ति वृक्षयोः फलानि पक्वानि सन्ति। अस्मिन् अभ्यासे
सप्तमी विभक्तेः प्रयोगज्ञानं कुत्र, कुत्रचित् इत्यादि अव्ययानां प्रयोगः, पुंलिंग, स्त्रीलिंग, नपुंसकलिंग शब्दानां सप्तमी विभक्ति रूपाणि इति विषयाः पठिताः। एतावता सप्तमपाठस्य अभ्यासभागः समाप्तः। अग्रिमभागे पुनः मिलामः। धन्यवादः।